नमो भगवते वासुदेवाय। अथ पञ्चदशोऽध्यायः। नारद उवाच। कर्मनिष्ठा द्विजाः केचित् तपोनिष्ठा नृपापरे। स्वाध्यायिन्ये प्रवचने ये केचित् ज्ञानयोगयोः। ज्ञाननिष्ठा यदेयानि कव्यान्यानन्त्यमिच्छता। दैवे च तद्भावे स्यादितरेभ्यो यथार्हतः। द्वौ दैवे पितृकार्ये त्रीनेकैकमुभयत्र वा। भोजयेषु समृद्धोऽपि श्राद्धे कुर्यान्न विस्तरम्। देशकालोचित श्रद्धा द्रव्यपात्रार्हणानि च सम्यक् भवन्ति नैतानि विस्तरात् स्वजनार्पणात्। देशे काले च सम्प्राप्ते मुन्यन्नं हरिदैवतं। श्रद्धया विधिवत् पात्रे न्यस्तं कामदुगच्छयम्। देवर्षि पितृभूतेभ्यः आत्मने स्वजनाय च अन्नं संविभजन् पश्येत् सर्वं तत्पुरुषात्मकम्। न दद्यादामि संश्राद्धे न चाद्याद्धर्मतत्त्ववित्। मन्यन्नैः स्यात् परा प्रीतिर्यथा न पशुहिंसया। नैतादृशः परो धर्मो नृणां सद्धर्ममिच्छितां। न्यासो दण्डस्य भूतेषु मनोवाक्कायजस्य यः। एके कर्म मयान्यज्ञान् ज्ञानिनो यज्ञवित्तिमाः। आत्मा संयमनेनीह जुह्वति ज्ञानदीपिते। द्रव्ययज्ञैर्यक्ष्यमाणं दृष्ट्वा भूतानि बिभ्यति। एषमा करुणो हन्यात् अतज्ञो ह्यसुतभ्रुवम्। तस्मात् दैवोपपन्नेन मुन्यन्नेनापि धर्मवित्। सन्तुष्टो हरिः कुर्यान् नित्यनैमित्तिकी क्रियाः। विधर्मः परधर्मश्च आभासे उपमाच्छलः। अधर्मशाखाः पञ्चेमा धर्मज्ञो धर्मवत्यजेत्। धर्मे बाधो विधर्मः स्यात् परधर्मोऽन्यचोदितः। उपधर्मस्तु पाखण्डो दम्भो वा शब्दभिच्छलः। यस्त्विच्छया कृतः पुंभिराभासो ह्याश्रमात् पृथक्। स्वभावो विहितो धर्मः कस्य निष्ठः प्रशान्तये। धर्मार्थमपि निहित यात्रार्थं वा धनो धनम्। अनीहानिहमानस्य महाहेरिव वृत्तिदा। सन्तुष्टस्य निरीहस्य स्वात्मा रामस्य यत्सुखम्। कुतस्तत्कामलोभेन धावितोऽर्थे हयादिशः। सदा सन्तुष्टिमनसः सर्वाः सुखमयादिशः। सर्गिराकण्टिकादिभ्यो यथोपानत्पदः शिवम्। सन्तुष्टः केन वा राजन् न वर्तेतापि वारिणा। औपस्थ्यजैव कार्पण्यात् गृहपालायते जनः। असन्तुष्टस्य विप्रस्य तेजो विद्या तपो यशः। स्रवन्तीन्द्रियलौल्येन ज्ञानं चैवावकीर्यते। कामस्यान्तं च क्षुत्रढ्यां क्रोधस्यैतत्त्वलोदयात्। जनो याति न लोभस्य जित्वा भुक्त्वा दिशो भुवः। पण्डिता बहवो राजन् बहुज्ञाः संशयच्छिदः। सदसस्पतयोऽप्येके असन्तोषात् पतन्त्यधः। असङ्कल्पाज्जयेत् कामं क्रोधं कामे विवर्जनात्। अर्थानर्थेच्छया लोभं भयं तत्त्वावमर्शनात्। अन्वीक्षिक्या शोकमोहो दम्भं महदुपासया। योगान्तरायान् मौनेन हिंसां कायाद्यनिहया। कृपया भूतिजं दुःखं दैवं जह्या समाधिना। आत्मजं योगवीर्येण निद्रां सत्त्वनिसेवया। रजस्तमश्च सत्त्वेन सत्त्वं चोपशमेन च। एतत् सर्वं गुरौ भक्त्या पुरुषो ह्यञ्जसा जयेत्। यस्य साक्षात् भगवती ज्ञानदीपप्रदे गुरौ। मर्त्या सद्भिः श्रुतं तस्य
सर्वं कुञ्जरसौजवत् ईसे वै भगवान् साक्षात् प्रधानपुरुषेश्वरः योगेश्वरैर्विमग्नाघ्रिर्लोकोऽयं मन्यते नरं षड्वर्गसंयमैकान्ताः सर्वा नियमै चोदिनाः तदन्ता यदि नो योगा नावहेयुः श्रमावहाः यथा वार्तादयो ह्यर्था योगस्यार्थं न बिभ्रति अनर्थाय भवेयुस्ते पूर्तमिष्टं तथा सतः यश्चित्तो विजये यत्तः स्यान्निः संगो परिग्रहः एको विविक्तशरणो भिक्षुर्भिक्षामितासनः देशे शुचौ समे राजन् संस्थाप्यासनमात्मनः स्थिरं समं सुखं तस्मिन् नासीतर्ज्वङ्गओमिति प्राणापानौ सन्निरुन्ध्यात् पूरिकुम्भकरेचकैः यावन्मनस्त्यजेत् कामान् स्वनासाग्रनिरीक्षणः यतो यतो निःसरति मनः कामे हतं रमत् ततस्तत् उपाह्यत्य हृदि रुन्ध्यात् शनैर्बुधः एवमभ्यसतश्चित्तं कालेनाल्पीयसायतेः अनिशं तस्य निर्वाणं यात्यनिन्दनवह्निवत् कामादिभिः प्रनाविद्धं प्रशान्ताखिलवृत्तियत् चित्तं ब्रह्म सुखस्पृष्टं नैवोत्तिष्ठेत तर्हिचित् यः प्रवृज्ये ग्रहात् पूर्वं त्रिवर्गावपि नात् पुनः यदि सेवेत तान् भिक्षुः स वै वान्तास्य पत्रिपः यैः स्वदेहस्मृतोनात्मा मर्त्यो विक्रमे भस्मसात् ता एनमात्मसात् कृत्वा श्लाघ्यन्ति ह्यः सत्यमाः गृहस्थस्य क्रियात्यागो व्रतत्यागो कठोरपि तपस्विनो ग्रामसेवा भिक्षोरिन्द्रियलोलता आश्रमापसदाह्येते खल्वाश्रमो विडम्बकाः देवमाया विमूढास्तान् उपेक्षेतानुकम्पया आत्मानं चेद्विजानीयात् परं ज्ञाने दुताशयः किमिच्छन् कस्य वा हेतोर् देहं पुष्णाति लम्पटः आहु शरीरं रथमिन्द्रियाणि हयानिभिः सोनमनेन्द्रियेशं वर्तमानि मात्रादिशरां च सूतं सत्त्वं बृहद्बन्धुरमीश षष्ठम् अक्षं दश प्राणिमधर्मे धर्मौ चक्रे विमानं रथिनं च जीवं धनुर्हितस्य प्रणवं पठन्ति शरं तु जीवं परमेव लक्ष्यम् रागो द्वेषश्च लोभश्च शोकमोहौ भयं मदः मानो विमानो सूया च माया हिंसा च मत्सरः रजः प्रमादः क्षुन्निद्रा सत्रवस्त्वेव मादयः रजस्तमः प्रकृतयः सत्त्वप्रकृतयः क्वचित् यावन्नकाय रथमात्मवशोपकल्पं तत्ते गरिष्ठ चरणार्चनयानशातं ज्ञानासिमच्युतबलो दददस्तशत्रुः स्वराज्यतुष्टोपशान्त इदं विजह्यात् नो चेत् प्रमत्तमसदिन्द्रियवाचिसूता नीत्वोत्पथं विषयदस्य सुनिक्षिपन्ति ते दस्य वहसय सूतममं तमोन्धे संसारकूप उर्मृत्युभये क्षिपन्ति प्रवृत्तं च निवृत्तं च द्विविधं कर्म वैदिकम् आवर्तेत प्रवृत्तेन निवृत्तेन स्मृते मृतं हिंस्रं द्रव्यमयं काम्यम् अग्निहोत्राद्य शान्तिदं दर्शश्च पूर्णमासश्च चातुर्मास्यं पशुः सुतः एतदिष्टं प्रवृत्ताख्यं हुतं प्रहुतमेव च पूर्तं सुरालया राम कूपाजीव्यादिलक्षणं द्रव्यसूक्ष्म विपाकश्च धूमो रात्रिरपक्षयः अयनं दक्षिणं सोम दर्श ओषधिविरुधः अन्नं रेत् इति क्षमेश पितृयानं पुनर्भवः एकैकस्येनानु पूर्वं भूत्वा भूत्वेह जायते निषेकादिश्मशानान्तैः संस्कारैः संस्कृतो दुजः इन्द्रियेषु क्रियायज्ञान् ज्ञाने दीपेषु जुह्वति इन्द्रियाणि मनस्यूर्मौ वाचि वैकारिकं मनः वाचं वर्णसमं नाये तमोङ्कारेश्वरे न्यसेत् ओङ्कारं बिन्दौ नादेतं तं तु प्राणे महत्यमुम् अग्निः सूर्योदिवा प्राणा शुक्लो रागोत्तरं स्वराट्
विश्वश्चितैजसः प्राज्ञस्तुर्य आत्मा समन्वयात् देवयानमिदं प्राहुर्भूत्वा भूत्वानुपूर्वशः आत्मयाज्युपशान्तात्मा यात्मस्थो न निवर्तते। या एते पितृदेवानां मयि वेद निर्मिते शास्त्रेण चक्षुषा वेद जनस्थोऽपि न मुह्यते। आदावन्ते जनानां सत् बहिरन्तः परावरं ज्ञानं ज्ञेयं वचो वाच्यं तमो ज्योतिस्त्वयं स्वयम् आभाधितोऽपि ह्याभासो यथा वस्तुतया स्मृतः दुर्घटत्वादैन्द्रियकं तद्वदर्थविकल्पितम् चित्यादीनामिहार्थानां छाया न कतिमापि न संघातो विकारोऽपि न प्रथम नान्वितो मृषा धातुवो वैवित्वाच्च तन्मात्रा वैर्विना न स्युर्ह्यसत्यवैविन्यसन्नवयवोऽन्ततः स्यात्सादृश्यभ्रमस्तावद् विकल्पे सति वस्तुनः जाग्रत्स्वापौ यथा स्वप्ने तथा विधि निषेधता भावाद्वैतं क्रियाद्वैतं द्रव्याद्वैतं तथात्मनः वर्त्यन् स्वानुभूत्येह त्रीन् स्वप्नान् दुनुते मुनिः कार्यकारणवस्त्वैक्यम् अर्शनं पटतन्तुवत् अवस्तुत्वाद्विकल्पस्य भावाद्वैतं तदुच्यते। यद् ब्रह्मणि परे साक्षात् सर्वकर्मसमर्पणम् मनुवाक्तनुभिः पार्थ क्रियाद्वैतं तदुच्यते। आत्मजायसुतादीना मन्येषां सर्वदेहिनां यत्स्वार्थकामयोरैक्यं द्रव्याद्वैतं तदुच्यते। यदि यस्य वा निषिद्धं स्यात् येन यत्र यतो नृप स तेनेहित कर्माणि नरो नान्यैरनापदि। एतैरन्यैश्च वेदोक्तैर्वर्तमानः स्वकर्मभिः गृहेऽप्यस्य गतिं न्यायात् राजंस्तद्भक्तिभाङ्नरः। यथा हि यूयं नृपदेव दुस्त्यजा दापद्गणादुत्तरतात्मनः प्रभोः यत्पादपङ्केरुः सेवया भवा नहार्सीन निर्जित दिग्गजः क्रतून्। अहं पुरा भवं कश्चित् गन्धर्व उपवर्हणः नाम्नातीते महाकल्पे गन्धर्वाणां सुसम्मतः रूपपेशलमाधुर्या सौगन्ध्यप्रियदर्शिनः स्त्रीणां प्रियतमो नित्यं मत्तस्तु पुरुलम्पटः। एकदा देवसत्रे तु गन्धर्वाप्सरसां गणाः उपहूता विश्वसृग्भिर्हरिगाथोपगायने अहं च गायस्तद्विद्वान् श्रीभिः परिप्लुतो गतः ज्ञात्वा विश्वसृजस्तन्मे हेलिनं से पुरोजसा। या हि त्वं सुधृतामासु नष्टश्रीः कृतहेलनः तावद्दास्यमहं यज्ञे तत्रापि ब्रह्मवादिनां शुश्रूषयानुसङ्गेन प्राप्तोऽहं ब्रह्मपुत्रिकां। धर्मस्ते ग्रहमे धियो वर्णितः पापनाशिनः गृहस्थो येन पदवी मञ्जसा न्यासिनामियात्। यूयं नृलोके बत भूरिभागा लोकं पुनाना मुनियोऽभियन्ति येषां ग्रहाणा वसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गं स वा अयं ब्रह्म महद्विमृग्यम्। कैवल्यनिर्वाणसुखानुभूतिः प्रियः सुहृद्वः खलु मातुलेय आत्मार्हणीयो विधिकृद्गुरुश्च नायस्य साक्षात् भवपद्मजादिभिः रूपं धिया वस्तुतयोपवर्णितं मौनेन भक्त्योपशमेन पूजितः प्रसीदतामेष स सात्वतां पतिः। श्रीशुकुवाच इति देवर्षिणा प्रोक्तं निशम्य भरतर्षभः पूजयामास सुप्रीतः कृष्णं च प्रेम विह्वलः। कृष्ण पार्थावुपामन्त्य पूजितः प्रययौ मुनिः श्रुत्वा कृष्णं परं ब्रह्म पार्थः परमो विस्मितः। इति दाक्षायणीनां ते पृथग्वंशाः प्रकीर्तिताः देवासुरमनुष्याद्या लोका यत्र चराचराः।
जय जय श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते युधिष्ठिरनारदसंवादे सदाचारनिर्णयो नाम पञ्चदशोऽध्यायः। पूर्णमिदं सप्तमः स्कन्धः। हरिः ओं तत्सत्।